नमस्कारः। अद्य ज्योतिषगणितस्य स्नातकोत्तरपाठ्यक्रमेऽस्मिन् भवतां समेषां छात्राणां मित्राणां च हृदयेन स्वागतं व्याहरामि। अद्यतनीयः यः खलु पाठः वर्तते 28 पाठः ग्रहाणाम् उदयास्तकालांशाः। एवञ्च यत् खलु पत्रं निर्धारितं वर्तते तद्वर्तते सप्तमं पत्रं केतकी ग्रहगणिताख्यम्। अनेनैव प्रकारेण पाठे ग्रहाणाम् उदयास्तकालांशाः विषये चर्चा वर्तते। अर्थात् ग्रहाणाम् उदयास्तौ केन प्रकारेण भवति इति। अयि भो मित्राणि, एतेषां समेषां विषयाणां रहस्योद्घाटनं भविष्यति पाठेऽस्मिन्। एतेषां विषयाणां तत्र मर्मज्ञानमपि भविष्यति अध्यायेऽस्मिन्। परञ्च अध्यायस्य वा पाठस्य अध्ययनात् पूर्वं पाठस्यापि कानिचित् उद्देश्यानि प्रतिपादितानि सन्ति। येषां ज्ञानं विना पाठे रुचिः एव न भविष्यति। अतः पाठे रुचिजागरणार्थम् एवञ्च अभीष्टलक्ष्यस्य प्राप्त्यर्थम् उद्देश्यानां ज्ञानम् अवश्यमेव कर्तव्यम्। अतः प्रथमं तावत् मया उद्देश्यानां प्रतिपादनं क्रियते। अत्र यत् खलु प्रथमम् उद्देश्यं वर्तते तद्वर्तते उदयास्तकालांशानां ज्ञानं प्रयोजनं तस्य प्रकारश्च सारल्येन ज्ञास्यति यः खलु पाठः पठिष्यति। अर्थात् ग्रहाणाम् उदयास्तकालांशानां किं प्रयोजनं वर्तते अत्र किञ्चित् समुपस्थाप्यते मया। किं भवति यत् धर्मशास्त्रेषु वा विवाहादिनिर्धारणेपि वा मुहूर्तानां निर्धारणेपि चेत् गुरुवस्तः स्यात् शुक्रास्तः स्यात् तद् कालः वा स कालः स तु शुभकरो न भवति। अतोस्माद् एव कारणात् ग्रहाणाम् एवञ्च शुक्रास्तः कदा भविष्यति, गुरुवस्तः कदा भविष्यति इत्यनेन प्रकारेण एतेषां समेषां प्रश्नानां समाधानार्थं तत्र उदयास्तकालांशानां ज्ञानम् अपेक्षते। अतः पाठे वा यः खलु पाठः पठिष्यति स तु उदयास्तकालांशानां ज्ञाने दक्षः भविष्यति। तदनन्तरं कालांशानां स्वरूपं तस्य सैद्धान्तिकं विवरणमपि सुगमेन ज्ञास्यति। अर्थात् कालांशानां किं स्वरूपं भवति, तत्र ग्रहाः केन प्रकारेण उदयत्वम् आपनोति, अर्थात् केन प्रकारेण कोऽपि ग्रहः उदयो भवति, केन प्रकारेण अस्तत्वं गच्छति, एतेषां समेषां विषयाणां ज्ञानं करिष्यति यः खलु पाठः पठिष्यति। वस्तुतः पाठेऽस्मिन् प्रथमतः ग्रहाणाम् उदयास्तकालांशानां प्रयोजनं तथा च तेषां वैशिष्ट्यं सिद्धान्तग्रन्थानुसारेण अत्र मया समुपस्थापितं वर्तते। एतदनन्तरं कलांशानां स्वरूपं तथा च तस्य आनयनं विवरणमपि पाठेऽस्मिन् दत्तमस्ति। अनेनैव प्रकारेण पाठे ग्रहाणाम् उदयास्त समेषां विषयाणामपि प्रतिपादनं वर्तते। पाठस्य अध्ययनात् पूर्वं कानिचित् पारिभाषिकपदानि सन्ति येषां ज्ञानम् अस्माभिः अवश्यमेव कर्तव्यम्। वस्तुतः यत् खलु प्रथमं पदं वर्तते तद्वर्तते मूर्तीनाम् अर्थात् ग्रहबिम्बानां। वस्तुतः यथा वयं जानीमः यत् ग्रहास्तु पिण्डस्वरूपाः। केन प्रकारेण तत्र बहुषु ग्रन्थेषु सिद्धान्तादिग्रन्थेषु पुराणेष्वपि उक्तं वर्तते यत् देवताः ग्रहस्वरूपाः। ते समेषां जनानां कृतशुभाशुभकर्मणां फलप्रदानार्थं ते ग्रहाः ग्रहस्वरूपाः वा ग्रहस्वरूपे तिष्ठन्ति इति। अतः ग्रहास्तु मूर्तिस्वरूपाः एवं च तस्य संज्ञा ग्रहबिम्ब इति क्रियते। तदनन्तरं यत् खलु अपरं पदम् आयाति सूर्यदीप्तौ, अर्थात् क्षितिजोर्धे सूर्यस्य दर्शनात् दीप्ति इत्युक्ते प्रभा। तदनन्तरं समायाति ईषद्युतिमताम्, अर्थात् अत्यल्प प्रकाशवतां ग्रहाणां पिहितम्, अर्थात् रवि प्रकाशग्रस्तम।
दृष्ट्यनुरोधः अर्थात दृष्टिसूत्रे दर्शनादर्शनत्वम् इति। तदनन्तरं समायाति दिग्दौष्ट्याधिकम् अर्थात प्रखर किरणानां प्रभावे समुद्भूतो दृष्टि विषयक दोषस्य आधिक्यम् इति तु। वस्तुतः सिद्धांत तत्व विवेके कमलाकरेण उक्तं वर्तते यत् सर्वे ग्रहाः प्रभाहीनाः परञ्च ते सूर्यप्रकाशादेव प्रकाशिताः भवन्ति। अतएव वेदेषु पुराणेष्वपि सूर्यस्य आत्मा स्वरूपं चर्चा वर्तते अर्थात समेषां पदार्थानाम् आत्मा सूर्यः वर्तते। सूर्याद् एव जनेषु पदार्थेषु वा प्राणस्य संचारः भवति अतोस्माद् एव कारणात् सूर्यस्य आत्मारूपेण चर्चा कृता वर्तते। तत्र आचार्य कमलाकरेण वक्ष्यते अर्थात सर्वे ग्रहाः तत्र नीलमया गोलाः सन्ति एवंच सूर्यः अग्निमयं सूर्यस्य पिंडम अग्निमयं पिंडम वर्तते अर्थात सूर्यस्य तेजादेव सर्वे ग्रहाः प्रकाशिताः भवन्ति इति। तदनन्तरं समायाति यत् पदं यत् उदयास्तं। वस्तुतः उदयास्तं तु द्विविधम्। एकं पूर्वापर क्षितिजे ग्रहाणां प्रतिदिनम् उदयास्तमानं, द्वितीयं सूर्यसान्निध्यवशात् यथा काले तेषां दर्शनादर्शनत्वम्। दर्शनादर्शनत्वस्य लोके लोपदर्शनेति व्यवहारः भवति। रवितः अंशात्मक माने कियन्मितान्तरे पृष्ठे सति कस्मिन् काले ग्रहस्य लोपः तथा च अंशात्मक माने कियत्यन्तरे अग्रे सति कस्मिन् काले तस्य दर्शनं भूस्थजनैः भवेत् इत्येतस्य ज्ञानाय ग्रहाणां कालांशाः सिद्धान्तग्रन्थे करणग्रन्थे च पठितानि सन्ति। वस्तुतः किं भवति यत् उक्तमपि वर्तते अर्थात् क्षितिजोर्ध्वं गतत्वात् दिनं क्षितिजाधो गतत्वात् रात्रिः, तदनन्तरं क्षितिजोर्ध्वं गतत्वात् उदयं क्षितिजाधो गतत्वात् अस्तमिति अस्य संज्ञा क्रियते। चेत् कोऽपि ग्रहः क्षितिजात् ऊर्ध्वोऽस्ति तस्य उदय इति संज्ञा क्रियते। परञ्च चेत् कोऽपि ग्रहः क्षितिजात् अधो तिष्ठति तदा तस्य अदर्शनत्वात् अस्त इति संज्ञा क्रियते। परञ्च ग्रहाः किं भवति यत्र ग्रहाः सूर्यसान्निध्यवशात् अर्थात् सूर्याणां किरणप्रसरणवशात् तेषाम् अदर्शनत्वं भवति अर्थात् ते ग्रहाः अत्यल्प तेजोमयाः एवञ्च सूर्यः अधिक तेजोमयः अतः तेषाम् अदर्शनत्वं भवति एव। ते तु तिष्ठन्ति एव वा भवन्ति एव, तेषां क्षरणं नैव भवति, परञ्च सूर्यस्य प्रकाशाधिक्यात् तेषाम् अदर्शनत्वात् अस्तसंज्ञा इति क्रियते। वस्तुतः लोकव्यवहारे शुभाशुभकार्याणि यात्रायां द्विरागमने वास्तुकर्मणि च ग्रहाणां लोपदर्शन सकाशादेव शुद्धाशुद्ध मुहूर्तानि उच्यन्ते। मुहूर्तानि कालाश्रितानि अतस्तु शुद्धाशुद्ध मुहूर्तानाम् आदेशार्थं स्फुटग्रहाणां सूर्यसान्निध्यवशात् घटितः लोपदर्शन काल साधनाय तेषां कालांशाः ग्रन्थेषु पठिताः सन्ति। ते कालांशाः वेदवशादेव पठिताः सन्ति अर्थात चेत् कोऽपि ग्रहः सूर्यात् कियन्मिते दूरे स्थितोऽस्ति तस्य दर्शनं भवति, एवञ्च चेत् कियन्मिते अग्रे गच्छति तदा तस्य दर्शनं भवति, एवञ्च यस्मात् स्थानात् तस्य अदर्शनत्वं यस्मात् स्थानपर्यन्तं भवति तस्यैव कालांश संज्ञा क्रियते। अर्थात ग्रह सूर्यात् एतन्मिते अंशे पूर्वे स्यात् तरहि तस्य दर्शनं न भविष्यति, एतन्मिते अग्रे स्यात् तरहि तस्य दर्शनं न भविष्यति। अतः ग्रन्थेषु कालांशाः पठिताः सन्ति। सूर्यसिद्धान्तोक्त उदयास्त किं वैशिष्ट्यं वर्तते अस्यापि अत्र प्रसंगानुगुण्येन मया व्याख्या क्रियते। सूर्यसिद्धान्तग्रन्थे यथोक्तम अर्कांशेन वा सूर्यांशेन अथोदयास्तमययोः परिज्ञानं प्रकीर्त्यते दिवाकरकराक्रांतर मूर्तिनाम् अल्पतेजसाम्। अस्य अर्थः क्रियते किं भवति यत्
अथ ग्रहयुति साधनानन्तरं दिवाकर क्राक्रांत मूर्तीनाम अर्थात दिवाकरस्य सूर्यस्य करैः अर्थात रश्मिभिः आक्रांताः अर्थात पीडिता ग्रहा वा मूर्तीनाम इत्युक्ते ग्रहबिंबानाम अर्थात सूर्यकिरण निकर पिहित बिंबानाम अल्पतेजसाम अर्थात अल्पिरश्मिवताम भौमादि ग्रह नक्षत्राणाम उदयास्तमयोः अर्थात उदयास्तमनकालयोः परिज्ञानम अर्थात सर्वतो भावेन ज्ञानम प्रकीर्त्यते अर्थात अत्र मया विविच्यते। तत्र किं भवति यत् प्रवह प्रेरणया पश्चिमाभिमुखं गच्छन् ग्रहरक्षाणां क्षितिज सान्निध्यात् यौ उदयास्तौ भवतौ तु दिनो तत्र दैनिकोदयास्तौ स्वस्वसावनत्वेन आख्यातौ अस्तः। तत्र किं नाम सावनम् अस्यापि प्रतिपादनमत्र मया क्रियते। अर्थात उदयात् उदयं यावत् भूमि सावन वासरः। किं भवति तत्र उदयात् अर्थात एकस्मिन् उदयात् अपर उदयं यावत् सावनदिनत्वम् इति कथ्यते। अधुना ईषद्युतिमतां ग्रहाणां सूर्यसान्निध्यवशात् तस्य प्रखर किरणावरोधेन यदर्शनं तेषाम् अस्तमयत्वं यच्च तस्मात् दन्तरितानां दर्शनं तत्तेषाम् उदयत्वमिति उदयास्तयोः की परिभाषा वर्तते। वस्तुतः अस्तत्वं क्षितिजाधो गतत्वादपि भवति, परञ्च तस्य व्यवहारे वा दैनिकचर्यायां व्यवहारो भवति। परञ्च किं भवति यत् धर्मशास्त्रेष्वपि पुराणेष्वपि ये नियमाः प्रतिपादिताः सन्ति तेषां फलोपपत्तिस्तु सूर्यकिरणसंगादेव भवति। अर्थात् चेत् कोऽपि ग्रहः सूर्यकिरणप्रसरणमार्गे आगच्छति एवञ्च तस्मिन् मार्गे तस्य चेत् अदर्शनं स्यात् तस्यैव ग्रहणम् अत्र भविष्यति एव। अतस्तयोः ज्ञानम् अस्मिन् पाठे अत्र मया समुपस्थाप्यते। अत्र उदयास्तयोः दिग्ज्ञानार्थम् एकः श्लोकः वर्तते। सूर्यादभ्यधिकः पश्चात् अस्तं जीवकुजार्कजाः ऊनाः प्रागुदयं यान्ति ज्ञशुक्रौ वक्रिणौ तथा ऊना विवस्वतः प्राच्याम् अस्तं चन्द्रज्ञ भार्गवाः व्रजन्त्यभ्यधिकाः पश्चात् उदयं शीघ्रयायिनः। अर्थात् अस्य श्लोकस्य अर्थः चेत् क्रियते तदा किं भवति यत् जीवार्ककुजाः, जीव इत्युक्ते गुरुः, अर्क इत्युक्ते सूर्यः, एवञ्च कुज इत्युक्ते मंगलः वा भौमः। अत्र अर्कपदेन वा अर्कजपदेन अर्कस्य आपत्यः पुमान् अर्थात् शनिः इति गृह्यते। सूर्याद् अभ्यधिकाः अर्थात् सूर्याद् अग्रतः अंशादिमानेन अधिकाः सन्तन्। पश्चात् अर्थात पश्चिमस्यां दिशि अस्तत्वं यान्ति। तथा च सूर्याद् ऊनाः पृष्ठस्थाः अंशादिमानेन न्यूनाः सन्तः प्रागुदयं पूर्वदिशि उदयं यान्ति इति तु अस्पष्टं वर्तते। ज्ञशुक्रौ अर्थात बुधशुक्रौ, वक्रिणौ अर्थात यदि वक्रगतिकौ भवतः तदा तथैव अर्थात सूर्याद् अग्रगतौ अधिकौ पश्चात् अस्तम सूर्याद् ऊनौ पृष्ठगतौ प्रागुदयं च यातः। अथ च शीघ्रयायिनः अर्थात सूर्यापेक्षया अधिकगतिकः चंद्रज्ञ भार्गव अर्थात चंद्र इत्युक्ते चंद्रः, ज्ञ इत्युक्ते बुधः, भार्गवः इत्युक्ते शुक्रः। विवस्वतः अर्थात सूर्यात्, ऊना अर्थात पृष्ठगताः न्यूनाः, प्राच्यामस्तम अर्थात पूर्वस्यां दिशि अस्तत्वम, अभ्यधिकाः अर्थात अग्रगताः अंशादिमानेन अधिकाः, पश्चाद उदयम अर्थात पश्चिमायां दिशि उदयं व्रजन्ति आप्नुवन्ति इति तु स्पष्टमेव वर्तते। अत्र श्लोकस्यास्य चेत् उपपत्तिः प्रसंगे यदा विचार्यते अर्थात ग्रहाणाम् उदयास्त प्रसंगे का उपपत्तिः वर्तते तथा किं स्वरूपं भविष्यति इत्यस्यापि विवरणम् अत्र मया प्रस्तूयते। यथा उक्तमपि वर्तते केचन ग्रहाः सूर्याद् अधिकगतिकाः सन्ति यथा चंद्रः, बुधः, अनेनैव प्रकारेण। एवंच केचन ग्रहाः सन्ति ये तु न्यूनगतिकाः सन्ति यथा गुरुः, शनिः इत्यादयः ग्रहाः।
तदनन्तरं गुरुभौमशनैः यतो सूर्याद् अल्पगतिकाः अतस्ते मार्गिणो वक्रिणो वा यदा सूर्याद् अग्रे अंशादिमानेन अधिका भवन्ति इति तु तदा तेषां गतीनाम् अल्पत्वात् प्रतिदिनं सूर्येण सह अंतरस्य ह्रास दिनान्ते किं भवति यत् स्वकालांशाल्पेन्तरे पश्चिमदिशि अस्तमनं भवितुमर्हति। ते च अस्तमानाद् यदा सूर्यात् पृष्ठगता अंशादिमानेन ऊनाः भवन्ति तदा अधिकगतेः सूर्यात् तेषां प्रतिदिनम् अंतरस्योपचयात् कालांशाभ्यधिके अंतरे जाते रात्रिशेषे सूर्योदयात् प्रागेव पूर्वदिशि तेषाम् उदयाः भवन्ति। सूर्याद् अधिकगतौ वक्रिणौ बुधशुक्रौ यदा सूर्याद् अग्रगतौ भवतः तदा वक्रत्वेन प्रतिदिनम् अंतरस्यापचयात् कालांशेल्पेन्तरे तयोः प्रतीच्याम् अस्तमनं भवति। एवञ्च सूर्यात् पृष्ठस्थयोः तयोः वक्रिणो प्रतिदिनं पृष्ठाभिमुखान्तरस्य उपचयात् कालांशाधिकेन्तरे जाते प्रागुदयः स्यात् इति तु स्पष्टमेव वर्तते। एवं सूर्यात् अधिकगतिकाः चंद्र बुधशुक्राः मार्गिणो यदा सूर्यात् पृष्ठस्थाः भवन्ति तदा तेषां गतीनाम् आधिक्यात् प्रतिदिनं सूर्येण सह अंतरस्य अपचयात् पूर्वस्याम् अस्तमनं भवति एव। तथा किं भवति यत् तानन्तरं यदा ते सूर्याद् अग्रस्थाः भवन्ति तदा कालांशेऽधिकेन्तरे जाते दिनान्ते प्रतीच्यां पश्चिमायां दिशि उदयश्च भवतीति गोलस्थितिवशात् अवगम्यते इति तु स्पष्टमेव वर्तते। अत्र सूर्याद् अधिकात् अल्पत्वं भार्धान्तरे अग्रपृष्ठगतत्वमेव बोध्यम्। वस्तुतः अत्र प्रसंगवशात् आधुनिक खगोलशास्त्रीयं विवरणम् अत्र मया प्रस्तूयते। पश्यन्तु तावत् आधुनिकानां सिद्धान्तेन ग्रहाः भुवश्च सूर्यमभितो दीर्घवर्तुलकक्षायां भ्रमन्ति परन्तु अत्र लाघवार्थं ग्रहभ्रमणमार्गं वृत्ताकारं प्रकल्प्य उदयास्तस्थितिः प्रदर्श्यते मया। यथा अस्मिन् क्षेत्रे स्वकक्षायां क बिन्दुतो ग्रहो भूस्थजनैः भगोले किं भवति यत् एकबिन्दौ दृश्यते। एवं ख ग घ च ट ज बिन्दुषु स्वकक्षायां भ्रमणग्रहो भकक्षायां भूवासिभिः 1 3 4 5 6 7 बिन्दुषु मार्गगतिरिव दृश्यते। परञ्च यदा ग्रहो स्वकक्षायां ट बिन्दुतोः अग्रे त न प म स क बिन्दुषु भवति तदा भकक्षायां सप्तबिन्दुतः परावृत्य वक्रगतिरिव 6 5 4 3 2 1 बिन्दुषु दृश्यते। अथाग्रे भूपृष्ठात् द्विसूर्यकेन्द्रगतं सूत्रं भकक्षायां यत्र लगति तत्र र इत्युक्ते रविबिम्बं भूस्थजनैः अचलं दृश्यते। स्वकक्षास्थः क बिन्दुतो ग्रहो भकक्षायां एक बिन्दौ दृश्यते। तत्र ग्रहस्य सूर्येण सह अंतरं बाहुल्यात् ग्रहबिम्बं विपुलम् अवलोक्यते। ततोग्रे स्वमार्गगत्या गच्छतो ग्रहस्य सूर्येण सह यथा यथा अंतरम् अपचीयते तथा तथा ग्रहः क्षीणो विभाति। एवं सूर्यात् कालांशतुल्यांतरे त्रिबिन्दौ वर्तमानो ग्रहे रवितीक्ष्णकिरणान्तर्गतेः सति भूवासिनाम् अदृश्यताम् एति गच्छति इत्यर्थः। तत्र चतुर्बिन्दोरपेक्षया त्रिबिन्दुगतो ग्रहो सूर्याद् अल्पः प्राक्क्षितिजासन्नेर्के प्राच्याम् अस्तत्वं गतः तत्र ग्रहस्य लोपः स्यात्। रविन्दौ ग्रहस्य परमान्तरत्वम् इति ततो मार्गगत्यैव भ्रमणग्रहो यदा सूर्याद् अग्रे कालांशेन्तरे पंचबिन्दु याति तदा अस्तंगते सूर्ये सति प्रतीच्यां क्षितिजात् उपरि ग्रहो दृश्यतां याति तत्र ग्रहस्य दर्शनं भवेत् इति तु स्पष्टमेव वर्तते। अथ च स्वकक्षायां मार्गगतिरेव
ट बिंदु तो बिंदोरग्रे त न क्रमेण गच्छन् ग्रहो स्वकक्षायां वक्रगतिरिव पश्चिमाभिमुखम सूर्यासन्ने पंचबिंदौ प्रतीच्यामेव अस्तम याति। पुनः र बिंदौ तस्य परमास्तत्वं भवति। तत्र किं भवति? पुनः र बिंदौ तस्य परमास्तत्वं भवत्येव। वक्र एव यदा त्रिबिंदुगतो भवति तदा रात्र्यंतरे नाम उसः कालात् प्रागेव पूर्वस्यां तस्योदयो भवतीति सर्वम् इति तु क्षेत्रेणैव स्पष्टं भवति। स्थितियं भूसूर्यान्तरालगते ग्रहकक्षायां दृष्टेति। एतेन बुधशुक्रावृजु पश्चिमायाम् उद्गम्य वक्रां गतिं प्राप्य तत्रैवास्तं प्राप्नुवन्ति। ततः पूर्वस्यां दिशि वक्रैव समुद्गम्य ऋजुत्वं सम्प्राप्य च तत्रैव च अस्तं भवति। परन्तु तत्र भूपरिष्ठकक्षायां भौमगुरुशनीनां सूर्यस्य स्थैर्ये तद्वत् उदयास्तौ न भवतः। किन्तु यदा ते सूर्याद् ऊनाः पृष्ठस्थाः कालांश अभ्यन्तर्गताः भवन्ति तदा पूर्वस्यां दिशि तेषाम् अस्तमनं दृश्यते। तथा यदा सूर्याद् अधिकाः अग्रगताः भवन्ति तदा दिनावसान समये पश्चिमायां दिशि तेषाम् उदयो दृश्यते इति तु स्पष्टमेव वर्तते। पश्यन्तु क्षेत्रेऽस्मिन् अत्र र इत्युक्ते रविः वर्तते, एवञ्च भू इत्युक्ते भूमिः वर्तते, एवञ्च यानि सूत्राणि सन्ति तानि सूत्राणि तु दृष्टिसूत्राणि सन्ति। तेषाम् अनुरोधेनैव ग्रहाणाम् उदयास्तसम्बन्धी विचारः क्रियते। पश्यन्तु तावत् आलेखेऽस्मिन् कीदृशं स्वरूपं भवति। अत्र कालांशस्योपलब्धिः कथं भवति इत्येतस्य वासना मया व्याख्यायते। प्रथमं तावत् नित्योदयास्तौ प्रत्यक्षसन्दर्शनेन सत्यपि सूर्यस्य सान्निध्यात् ग्रहाणाम् उदयलक्षणेपि तदुदयो न दृश्यते। वस्तुतः किं भवति यत् क्षितिजोर्ध्वं गतत्वात् उदयं क्षितिजाधो गतत्वात् अर्थात् अदर्शनात् इति अस्तसंज्ञा क्रियते। सूर्यस्य सान्निध्यात् तत्तेजः प्रभावात् दृग्दौष्ट्याधिक्य प्रसंगात् अतो तत्र किं भवति तत्र सूर्याद्यावतान्तरेण ग्रहस्य समुदयास्तम अस्तश्च स्यात् ते कालभागाः असकृद्वेधेन समवगम्य ग्रंथेषु पठिताः सन्ति। तत्र सूर्यसान्निध्यवशात् कियन्मिते शीघ्रकेन्द्रांशे सति ग्रहस्योदयो अस्तमयश्च स्याद् इति तावन् मध्यमग्रहसमन्वयेन निबध्यते इति तु अस्पष्टं भवति। अत्र रवेरल्पगतिकत्वात् भौमगुरुशनिना सूर्यसान्निध्यवशेन पूर्वस्याम् उदयः पश्चिमस्यां दिशि अस्तश्च स्यात्। सूर्याद् अधिकगतिकग्रहस्तु पश्चिमायाम् उदेति पूर्वस्याम् अस्तमेति इति तु अस्पष्टमेव वर्तते। तत्र वक्रगतिकौ बुधशुक्रयोरेव अल्पगतिकत्वेन तयोः पूर्वस्याम् उदयो पश्चिमस्यां दिशि अस्तश्च स्यात्। तेन मार्गी बुधशुक्रौ पूर्वस्यां दिशि उद्गम्य वक्रत्या तत्रैवास्तं भजते। ततोऽनन्तरं वक्रगतौ तौ प्राच्याम् उद्गम्य मार्गत्या तत्रैव चास्तं व्रजेताम् इति विशेषः अत्र वर्तते। अथ शीघ्रकेन्द्रांशस्य ज्ञाने भौमगुरुशनीनां सूर्यैव शीघ्रोच्चं भवति इति तु स्पष्टमेव वर्तते। यथा उक्तमपि वर्तते यत् युगे सूर्यज्ञशुक्राणां ख चतुष्कगृदार्णवः कुजार्की गुरुशीघ्राणां भगणा पूर्वयायिनाम् इंदोरसाग्ने त्रित्रेषु सप्तभूधरमार्गणा दस्यतृष्टसाङ्काक्षी लोचनानि कुजसितु इत्यनेन प्रकारेण अर्थात भौमगुरुशनीनां सूर्यैव शीघ्रोच्चं भवति स्पष्टमेव वर्तते। सूर्यसिद्धान्तेऽपि इत्थमेव उक्तं वर्तते। सिद्धान्तशिरोमणौ आचार्यभास्करेणापि इत्थमेव वक्ष्यते। एवञ्च तत्र श्रीपतिना सिद्धान्तशेखरेऽपि इत्थमेव भणितम्। तत्र भगणाध्याये अस्य प्रतिपादनं वर्तते। वस्तुतः किं भवति अग्रे यत् शीघ्रोच्चस्थाने स्थितानां तेषां परमास्तः स्यात्। ततो अनन्तरम् अधिकगतिकत्वात् रविरग्रतो गच्छति।
ग्रहास्तु पश्चादवलम्बिताः भवन्ति। तत्र यदा कालांशमन्तरं भवति तदा सूर्यस्य सान्निध्यवशात् रात्रिशेषे तेषां पूर्वस्यां समुदयो दृश्यते। अतोऽत्र यथोक्तमपि वर्तते यत् प्रतिवृत्तं कक्षावृत्तं च विन्यस्य पठितकालांशसमये स्फुटकेन्द्रांशे शीघ्रफलानयनवत् फलम् आनीय तस्य चापमानं तेन युक्ताः कालभागाः तेषाम् उदयकेन्द्रांशाः भवन्ति। यथोक्तवत् अनुपातेन यथा त्रिज्यया यदि कालांशम् अस्पष्टकेन्द्रज्या लभ्यन्ते तदा अन्तफलज्यया किमिति जाता फलचापज्या अस्याश्चापं फलचापम्। अतः भौम गुरु शनीनाम् उदयकेन्द्रांशाः फलचापयुतकालांशसमाः स्युः। अत्र रवेरुदयत्वात् स्फुटकेन्द्रांशाः कालांशा अस्य का इति संज्ञा क्रियते। अतः सूत्रात्मकरूपेण चेद् विचार्यते तदा अन्तफलज्या इत्यस्य ज्या अ इति संज्ञा क्रियते, फलचापज्या इत्यस्य ज्या चा इत्यस्य संज्ञा क्रियते। अतः ज्या चा इत्युक्ते ज्या का गुणित ज्या आ भाजित त्रिज्या अस्याश्चापं चा इति समागच्छति। अतः भौमगुरुशनीनाम् उदयकेन्द्रांशाः चाधनकालांशाः। अतः कालांशाः इत्युक्ते केन्द्रांशाः ऋणच्चा इति समायाति इति तु सरलमेव वर्तते। अनया रीत्या साधिताः कालांशाः ग्रन्थेषु पठिताः सन्ति। तेषां मानानि केतकीग्रहगणिते पूर्णेशः खसरेन्दवेति प्रकारेण पठितानि सन्ति। तथा उक्तमपि वर्तते तत्रादौ निरक्षदेशीयानि लोपदर्शनानि अत्र प्रदर्शयन्ति। पश्यन्तु तावत् अग्रे किं भवति। अस्य कृते श्लोकः वर्तते, अर्थात् पूर्णेशः खसरेन्दवः खगिरिशाः पूर्णग्रहाः षड्रसाः पूर्णग्रामवसुन्धरा विघटिकाश्चन्द्रादिनाखेसदाम् एतावद्विवरं रविद्युचरयोः तदोदये स्यात्कदा तज्ज्ञात्वा तिथिपत्रतो विगणयेत् तत्कालखेटापमम् इत्यनेन प्रकारेण अत्र प्रतिपादितं वर्तते। अस्य श्लोकस्य चेत् अर्थः क्रियते, अर्थात् चन्द्रादि खेसदां। ख इत्युक्ते आकाशं, खे इत्युक्ते आकाशे, सदाम् इत्युक्ते चराणाम्, अर्थात् गगने चराणां चन्द्रादिग्रहाणां। विघटिका अर्थात् लोपदर्शनानि क्रमेण पूर्णेशाः अर्थात् पूर्ण इत्युक्ते शून्यम्। अनेनैव प्रकारेण ईस् इत्युक्ते एकादशः अर्थात् एक एक शून्य। खसरेन्दवः इंदु इत्युक्ते एक सर इत्युक्ते पंच, ख इत्युक्ते शून्यम्। अनेनैव प्रकारेण या संख्या समायाति सा आयाति 1 5 0। अत्र ज्योतिषशास्त्रे अंकानां वामतो गतिः इति नियमः वर्तते। अनेनैव नियमेन येषां विपरीतक्रमेण गणना क्रियते। तदनन्तरं समायाति खगिरीशः। ख इत्युक्ते शून्य, गिरीश इत्युक्ते शङ्करः, भवः रुद्रः, एकादशः। पूर्णग्रहाः, पूर्ण इत्युक्ते शून्यं, ग्रह इत्युक्ते 9 अर्थात् 90। षड्रसाः, षड् इत्युक्ते षड्, रस इत्युक्ते मधुराम्ल लवण कटुक कषाय तिक्त इत्यनेन प्रकारेण षड्रसाः सन्ति। अतः षड्षष्ठी इति संख्या समायाति। पूर्णग्रामवसुन्धराः इत्यनेन प्रकारेण 1 3 0 समायाति। अतः रविद्युचर्योः अर्थात् समर्यगः तत्र रविद्युचर्योः अर्थात् सूर्यादिग्रहयोः एतावद्विवरम् अर्थात् एतत् तुल्यम् अन्तरम् अस्तोदये कदा स्यात् इति तिथिपत्रतः अर्थात् पंचांगेभ्यो तद्ज्ञात्वा तत्कालखेटोपमम् अर्थात् अस्तोदयकालिकग्रहस्य क्रांतिं विगणयेत्। अर्थात् रविग्रहयोः तत्र कथ्यते यत् उदयोः अस्तयोः वा अन्तरं स्वल्पफलैः समं कदा भवति इति पंचांगस्थग्रहेभ्यो विज्ञाय तत्कालोत्पन्नस्य ग्रहस्य त्रिप्रश्नाधिकारोक्तरीत्या स्फुटक्रांतिः साध्या इति। अनेनैव प्रकारेण चन्द्रादिग्रहाणां लोपदर्शनं केन प्रकारेण भवति इत्यस्य सारणी अपि अत्र पश्यन्तु किं वर्तते। अस्माकं निरक्षदेशगानाम् उपर्युक्तफलकृतलोपदर्शनानि गोचरी भवेयुः। अत्र 10 फलानि इत्युक्ते 1 अंशः, तेन भौमस्य 1 50 अधिक 100
पलम इत्युक्ते 15 अंशमितमन्तरं क्षितिजात् उपरिस्थस्य भौमस्य क्षितिजात् अधस्थितस्य च मध्ये यदा भवति तदा भौमस्य दर्शनं भवति इत्यर्थः। अत्र बुधशुक्रयोः कालांश विषये सिद्धांत शिरोमणौ विशेषोक्तिः लभ्यते। किं पश्यन्तु तावत् अग्रे। ज्ञशुक्रावृजु तत्र उक्तं वर्तते यत् ज्ञशुक्रावृजु प्रत्यगुद्गम्य वक्रां गतिं प्राप्य तत्रैव यातः प्रतिष्ठां ततः प्राक् समुद्गम्य वक्रावृजुत्वं समासाद्य तत्रैव चास्तं व्रजेताम्। अस्यार्थः क्रियते चेत् बुधशुक्रौ तु यदा ऋजु भवतः तदा अधिकगतित्वात् प्रतीच्याम् उदगच्छतः ततः तत्रैव वक्रतां प्राप्य च अस्तं गच्छतः ततस्तयैव वक्रतया गत्या प्राच्याम् उद्गम्य ततो अवक्रतां प्राप्य अधिकगतित्वात् प्राच्यामेव अस्तं व्रजेताम्। अनेन प्रकारेण बुधशुक्रयोः विषये किञ्चित् विशेषः वर्तते। अनेनैव प्रकारेण चेत् पाठस्यास्य सारांशरूपेण अध्ययनस्य इच्छा वर्तते, अर्थात् का वर्तते पाठस्यास्य सारांशिका तत्तु मया समुपस्थाप्यते। अथ किं भवति यद् विश्वदवृत्त तस्यापरपर्यायः कालवृत्तः नाडीवृत्तश्च। अतो कालवृत्तीयाः अंशाः कालांशेति परिभाषा भवत्येव। स्वकक्षायां ग्रहाणां सत्ता सत्त्वेपि सूर्यदीप्तौ लुप्ते सति ते भूस्थैर्जनैः दृष्टिपथे पठितकालांशान्तरस्थितकाले नायाति। एतत्सर्वम् अस्मिन् पाठाध्ययनेन सारल्येन सम्यक् अवगम्यते। इत्यनेन प्रकारेण पाठस्यास्य अत्रैव परिपूर्तिः भवति इत्युक्त्वा प्रणमामि विरमामि। जयतु संस्कृतं, जयतु भारतम्।